अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतेन कार्यक्रममाध्यमेन देशवासिनां समक्षं निजविचारान् उपस्थापयेत्। आकाशवाण्या दूरदर्शनस्य च समस्तवाहिनीभिः नियतमस्ति प्रसारणम्। मासिकस्य प्रसिद्धस्य एतस्य रेडियो कार्यक्रमस्य एतत् 34+100तमं संस्करणं भवेत्। दिल्ल्यां साकेत इत्यत्र भवनध्वंसदुर्घटनायाम् एतावता 9 जनाः सुरक्षितरूपेण निष्कास्य चिकित्सालयं प्रापिताः। अनेके जनाः भवनावशेषे निबद्धाः इति आशङ्क्यमानमस्ति। साहाय्योद्धारकार्यं सवेगं तत्र प्रवर्तमानम्। दिल्ल्युत्तरप्रदेश बिहार राजस्थान हिमाचल प्रदेशान् समेत्य 10 राज्येषु वृष्टेः झञ्झावातस्य च सञ्चेतना। अनेकस्थलेषु 80 किलोमीटर परिमितवेगयुतः भवितुम् अर्हः वायुः इति ऋतुविज्ञानविभागेन सम्भावितम्। सिंगापुर ओपन इत्येतस्यां बैडमिंटन क्रीडायाः प्रतियोगितायां सात्विकचिरागरूपस्य भारतीययुगलस्य भद्रतरं प्रदर्शनम्। अद्य निर्णायके प्रतियोगिता वैजयन्ती ख्यापके च द्वन्द्वे भारतीययुगलम् इण्डोनेशियादेशीययुगलं सम्मुखीकुर्यात्। ऐषमः इंडियन प्रीमियर लीग इत्याख्य क्रिकेट प्रतियोगितायाः अन्तिमा निर्णायिका च स्पर्धा अद्य। एषा हि निर्णायिका स्पर्धा गुजरात टाइटन्स रॉयल चैलेंजर्स बेंगलुरु इत्येतयोः दलयोः मध्ये भवेत्। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने मन की बात इत्येतेन कार्यक्रममाध्यमेन देशवासिनां समक्षं निजविचारान् उपस्थापयेत्। मासिकस्य प्रसिद्धस्य एतस्य रेडियो कार्यक्रमस्य एतत् हि 34+100तमं संस्करणं भवेत्। एषः कार्यक्रमः आकाशवाण्याः अथ दूरदर्शनस्य सर्वाभ्यः वाहिनीभ्यः प्रसारितः भवेत्। प्रधानमंत्री मोदी एक्स इत्येतस्मिन् जनसञ्चारमाध्यमे अपि तत्सम्बद्धं चित्रं प्रसारितवान्। अथ मन की बात इत्यस्य अङ्कम् एतं द्रष्टुं स्मारितवान्। असौ लिखितवान्, समाजः येन उत्कृष्टः जायते तादृशीनां प्रेरणाप्रदजीवनयात्राणां प्रदर्शनं सर्वदा सुखदायकं भवति इति। म्यांमार देशस्य राष्ट्रपतिः यू मिन आंग ह्लाइंग इत्यसौ 5 दिवसीयायां भारतयात्रायामस्ति। ह्यः यात्रायाः प्रथमे दिने असौ बोधगया स्थितं महाबोधिमन्दिरं सम्प्राप्य विशिष्टं पूजानुष्ठानं विहितवान्। भगवदर्चनां कृत्वा असौ स्वकीयस्य आधिकारिकप्रवासक्रमस्य शुभारम्भं विहितवान्। बोधगया विमानपत्तने बिहारराज्यस्य राज्यपालवर्यः तदीयं भव्यं स्वागतं विहितवान्। अवधानयोग्यं यत् म्यांमारदेशे राष्ट्रपतिरूपेण दायित्वग्रहणस्य प्रायः 2 मासानन्तरं तदीया एषा प्रथमा भारतयात्रा अस्ति इति। रक्षामंत्री राजनाथ सिंहः लखनऊ नगरे नौसेना शौर्यवाटिका इत्येतस्याः उद्घाटनं कृतवान्। भारतीय नौसेनायाः शौर्यपराक्रम प्रविधिक्षमताभ्यः समर्पिता एषा वाटिका चक गजरिया सिटी इत्यत्र विकसिता अभवत्। अत्र स्थापितः सेवानिरतः युद्धपोतः INS गोमती इत्येषः पर्यटकेभ्यः मुख्याकर्षणस्य केन्द्ररूपं भविष्यति। नौसेना शौर्यवाटिकायाम् आगन्तृपर्यटकाः भारतीय नौसेनायाः योगदानं पराक्रमं च प्रत्यक्षं ज्ञास्यन्ति। देशस्य रक्षायां नौसेनायाः भूमिकां च ते अवगमिष्यन्ति इति। साथियों, लखनऊ में इस नौसेना शौर्य वाटिका का उद्घाटित होना मैं समझता हूं केवल लखनऊ वासियों अथवा प्रदेशवासियों के लिए नहीं, बल्कि व्यक्तिगत रूप से हमारे लिए भी बहुत ही सम्मान और यह गौरव का क्षण है। साथियों, आने वाले समय में नौसेना शौर्य वाटिका लखनऊ के लिए एक प्रेरणा स्थल तो बनेगा ही, बल्कि एक टूरिस्ट हब के रूप में यह बनेगा और यह लखनऊ की पहचान बनेगा, यह मेरा पक्का विश्वास है। ये सारी चीजें मैं मानता हूं बढ़ते हुए उत्तर प्रदेश की तस्वीर हैं, जो हमारे मुख्यमंत्री योगी आदित्यनाथ जी के नेतृत्व में उत्तर प्रदेश आगे बढ़ रहा है।
देशे लोकपरिदेवना निवारण व्यवस्थाम् अतिसरलां प्रविधिपरां नागरिककेन्द्रितां च कर्तुं विशिष्टः पदक्षेपः प्रशासनेन सङ्कल्पितः। सम्बद्धमन्त्रालयस्य प्राशासनिकपरिष्कृतिप्रभागेन DARPG इति लोकपरिदेवना विभागेन च भाषिणी इति तन्त्रांशसहयोगेन समाधान दीदी नाम्ना कृत्रिमप्रज्ञासमन्वितः ध्वनिसंवलितः सन्देशकक्षः विकसितः अस्ति। एतस्यैव शुभारम्भं केन्द्रीयमन्त्री डॉक्टर जितेन्द्र सिंहः कृतवान्। और आज ये जो चैटबॉट लॉन्च किया गया है 22 भाषाओं के अतिरिक्त दूसरी भाषाओं को भी इसमें शामिल करने की प्रक्रिया प्रारंभ कर दी है, ताकि नागरिक को सुविधा रहे और विशेषकर वो नागरिक जो पढ़ने लिखने में शायद इतना सामर्थ्य ना रखते हों या जो दिव्यांग हैं या जो बहुत बुजुर्ग हैं, उनको ईज़ ऑफ यूजिंग द ग्रीवेंस मैकेनिज्म रहे। बल्कि मैं तो ये कहूँगा एक वाक्य में कि दिस चैट बॉट इज़ डेमोक्रेटाइजेशन ऑफ गवर्नमेंट ऑफ इंडियाज़ ग्रीवेंस रिड्रेसल मैकेनिज्म या CP ग्राम। दिल्ल्याः दक्षिणवर्तिनः साकेत मेट्रो स्थानकस्य समीपं किञ्चन पञ्चतलयुतं भवनं ध्वस्तं जातम्। सूचनायाः अनुसारम् एतावता न्यूनातिन्यूनं 9 जनाः ततः संरक्ष्य चिकित्सालयं प्रेषिताः सन्ति। इतोपि अनेके जनाः ध्वस्तभवनावशेषे निबद्धाः सन्ति इति आशङ्क्यमानमस्ति। आरक्षिविभागस्य अग्निशमनविभागस्य च दलाभ्यां सह NDRF इत्यस्य दले अपि तत्र युद्धस्तरे साहाय्योद्धारकार्ये संलग्नानि सन्ति इति। तत्रैव एतां घटनामालक्ष्य राष्ट्रियापत्प्रतीकारबलस्य कमाण्डेण्ट् पदासीनः सुनीलकुमारसिंहः विज्ञापितवान् यत् NDRF इत्यस्य दलद्वयम् अत्र कार्यरतमस्ति। अवशेषपरिष्करणकार्यम् अत्र सवेगं प्रवर्तमानमस्ति इति। NDRF की 2 टीमें यहाँ पे काम कर रही हैं। जब NDRF की टीम आई तो हमने 4 लाइव विक्टिम्स के लिए और एक अनकॉन्शियस विक्टिम्स के लिए अभी तक हमने रिट्रीव किया है। हमारी जो इक्विपमेंट्स के साथ में सर्च होती है वो हमने कर ली है। कनाइन के साथ में जो सर्च होती है वो हमने कर ली है। अभी कोई ट्रेस लाइव विक्टिम का और अनकॉन्शियस या डेड विक्टिम का नहीं मिला है। अब मैकेनिकल एफर्ट JCB के साथ में शुरू हो गए हैं। मलबा बहुत ज़्यादा है, मलबा हटाने का काम जैसे जैसे आगे बढ़ता है और उसमें अगर हमें कुछ ट्रेसेस मिलते हैं किसी लाइव विक्टिम के या अनकॉन्शियस विक्टिम के तो हम अपना काम करेंगे। अभी तक हमारी तरफ से कोई रिपोर्ट नहीं है। सोनार बांग्ला इत्येतेन प्रणेन सह भाजपा इत्येतन्नेतृत्वयुतं प्रशासनं भ्रष्टाचारविरुद्धं प्रबलकार्यजातं सम्पादयत् अस्ति। अपरत्र तृणमूल कांग्रेस इति दलं निर्वाचनात् पश्चादपि जनाक्रोशं प्रत्यक्षीकरोति। एतं जनाक्रोशमेव ममता बनर्जी इत्येतस्याः भ्रातृव्यः तृणमूल कांग्रेस इत्येतस्य दलस्य च सांसदः अभिषेक बनर्जी इत्यसौ ह्यः पुनरपि सोढवान्। वस्तुतः पश्चिमबङ्गालराज्ये निर्वाचनपरप्रचारादिक्रमे ममताभिषेकादयः मुख्यरूपेण केन्द्रीयारक्षितारक्षिबलं भर्त्सयन्तः भवन्ति स्म। परं ह्यः एतेन एव बलेन अभिषेक बनर्जी इत्यसौ जनाक्रोशात् प्रमोचितः। दिल्ल्युत्तरप्रदेश बिहार राजस्थान हिमाचल प्रदेशान् समेत्य 10 राज्येषु वृष्टेः झञ्झावातस्य च सञ्चेतना अस्ति। अनेकेषु स्थानेषु 80 किलोमीटर परिमितवेगयुतः वायुः भवितुम् अर्हः इत्येतत् ऋतुविज्ञानविभागेन उक्तमस्ति। सिंगापुर ओपन इत्येतस्यां बैडमिंटन क्रीडायाः प्रतियोगितायां सात्विकचिरागरूपस्य भारतीययुगलस्य भद्रतरं प्रदर्शनम्। अद्य निर्णायके प्रतियोगितावैजयन्तीख्यापके च द्वन्द्वे भारतीययुगलम् इण्डोनेशियादेशीययुगलं सम्मुखीकुर्यात् इति अवधातव्यम्। ऐषमः इंडियन प्रीमियर लीग इत्याख्या प्रतिथा प्रतियोगिता साम्प्रतम् अन्तिमसोपानं प्राप्तवती। वस्तुतः एतस्याः प्रतियोगितायाः अद्य अन्तिमा निर्णायिका च स्पर्धा रात्रौ क्रीडिता जायेत। एषा हि निर्णायिका स्पर्धा गुजरात टाइटन्स रॉयल चैलेंजर्स बेंगलुरु इत्येतयोः दलयोः मध्ये भवेत्। दलद्वयेन वस्तुतः साम्प्रतं यावत् एकवारं प्रतियोगिता वैजयन्ती सम्प्राप्ता अस्ति। अतः प्रतीक्षिता हि एषा स्पर्धा समत्वेन दृश्यमाना अस्ति। दलाभ्याम् एताभ्याम् अन्तिमस्पर्धायां स्वस्वसम्पूर्णकौशलपुरस्सरं विजयाय प्रयत्येत इति
क्रिकेट् क्रीडानुरागिभिः भृशम् अनुमीयमानमस्ति। अहमदाबादनगरस्य नरेन्द्रमोदी क्रीडाङ्गणं रोमाञ्चकस्य अन्तिमस्य स्पर्धाविशेषस्य एतस्य आयोजनाय तावत् सर्वथा सज्जमस्ति, यत्र हि विजयकीर्तिः किं दलं शोभेत इति सर्वतः प्रतीक्षमाणमस्ति। ब्राज़ील् देशस्य युवक्रीडकः जोआओ फ्रोन्सेका इत्यसौ फ्रेञ्च् ओपन् टेनिस् इत्याख्यायां प्रसिद्धप्रतियोगितायां विशिष्टं प्रदर्शनं विधाय प्रख्यातं क्रीडकं नोवाक् जोकोविच् इत्येतं पराजितवान्। एवम् ऐतिहासिकं प्रदर्शनं विधाय वस्तुतः तेन इतिहासः सृष्टः। वस्तुतः 25तमीं मुख्यां प्रतियोगितां जेतुं सर्वात्मना प्रवृत्तस्य सर्बियादेशीयस्य टेनिस् क्रीडकस्य नाम नोवाक् जोकोविच् इत्येतस्य एतत् प्रतियोगिता परम् अभियानं तृतीयचक्रे एव समाप्तम् अभवत्। एवं सम्प्रति सर्वथा निश्चितं जातमस्ति यत् ऐषमः फ्रेञ्च् ओपन् इत्याख्यायाः प्रसिद्धप्रतियोगितायाः पुरुषैकलवर्गे कश्चन नूतनः क्रीडकः एव विजेता भविष्यति इति। ध्यातव्यमस्ति यत् इतः पूर्वं गतविजेता कार्लोस् अल्कराज़् इत्यसौ व्रणकारणात् प्रतियोगितायाम् एतस्यां भागम् एव ग्रहीतुं न समर्थः अभवत्। अथ च टेनिस् क्रीडायां पुरुषवर्गे प्रथमक्रमाङ्कासीनः यानिक् सिनर् इत्यसौ अपि प्रतियोगितायाः एतस्याः प्रारम्भिकचक्रे एव पराजितः भूत्वा बहिः जातः अस्ति इति। चैम्पियन्स् लीग् फुट्बाल् इत्येतस्याः प्रतियोगितायाः अन्तिमे निर्णायके च द्वन्द्वे गतविजेत्री फ्रांस् देशसम्बद्धं पेरिस् सेण्ट् जर्मेन् इत्येतत् दलम् अथ ग्रेट् ब्रिटेन् देशसम्बद्धं आर्सेनल् इत्येतत् दलं च परस्परं सम्मुखे अभवताम्। पेरिस् सेण्ट् जर्मेन् इत्येतस्य दलस्य उद्देश्यं द्वितीयवारं प्रतियोगिता वैजयन्तीम् एताम् अधिगन्तुमासीत्। अपरत्र आर्सेनल् इत्येतस्य दलस्य लक्ष्यं तु 20 वर्षेभ्यः परं पदकन्दुकक्रीडायाः विशिष्टायाः प्रतियोगिता वैजयन्त्याः स्वायत्तीकरणमासीत्। तावत् ह्यः दलयोः एतयोः मध्ये जातायां रोमाञ्चकस्पर्धायाम् अन्ततः विजयः पेरिस् सेण्ट् जर्मेन् इत्येतस्मै दलाय प्राप्तः इति पदकन्दुकक्रीडानुरागिभिः ज्ञातव्यतथ्यम्। प्रियाः वार्तावलीवीक्षकाः, जानन्ति एव भवन्तः यत् संस्कृतजगता सम्बद्धः वार्तावलीकार्यक्रमः ह्यः सायं 7:30 DD न्यूज़ वाहिनीतः प्रसारितः जातः। तावत् एतस्य एव कार्यक्रमस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7 अपि द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलच्चित्रम्। धेनूरनपस्फुरन्ति भेद तिरस्कारे सर्गांतर कर्मत्वम, माने अगर आप भेदों को तिरस्कार, मतलब भेदों का तिरस्कार अगर होता है, जहाँ पे हम ये हैं और आप ये कुछ और हैं, इसको अगर हम अलग कर दें तो उसमें से जो कर्म का करने की जो क्षमता है, राइट, वो बहुत ज़्यादा बढ़ जाती है। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।